गते व्याख्याने तत्र अस्माभिः अष्टविधयुक्तयः दृष्टाः यैः ग्रन्थस्य स्ट्रक्चर् स्वरूप रूपरेखा निर्माणं सम्यक् भवति इति। अधिकरणं, विधानम्, उद्देशः, निर्देशः, पूर्वपक्षः, उत्तरपक्षः, अतिक्रान्तावेक्षणम्, अनागतावेक्षणम् इति एताः अष्टयुक्तयः दृष्टाः। अधुना अग्रे पश्यामः इतोपि चतस्रः युक्तयः सन्ति अस्मिन् प्रविभागे टु स्ट्रक्चर् अ थीसिस्। नवमयुक्तिः भवति अतिदेशः इति। तस्य निर्वचनं किम् इति चेत् आचार्यः कौटिल्यः कथयति उक्तेन साधनम् अतिदेशः इति। तत्र अयं विशेषः अस्ति यत् अस्याः युक्तेः अतिदेशयुक्तेः अग्रिमायाः युक्तेः प्रदेशयुक्तेः साम्यमस्ति। पुनः इतः पूर्वम् अतिक्रान्तावेक्षण अनागतावेक्षणे इत्याख्ये युक्ती स्तः। तयोः मध्ये किञ्चित् साम्यमस्ति। तन्नाम अतिक्रान्तावेक्षणम् अनागतावेक्षणम् इति पूर्वत्र यत् विवृतम् उत्तरत्र यद् विवृतं तत् प्रसक्ते स्थले तस्य उल्लेखमात्रं क्रियते इति। एवमेव अत्र अतिदेश प्रदेशयुक्त्योः विषये अपि किञ्चित् स एव अंशः अस्ति। किमस्ति इति चेत् पूर्वत्र कश्चन नियमः उक्तः, तस्य नियमस्य प्रसक्ते सन्दर्भे पुनरुपयोगः, सन्दर्भसाजात्यमस्ति, सन्दर्भसमानता अस्ति इति कारणेन भिन्नसन्दर्भे भिन्नप्रकरणे अन्यस्य कस्यचन विचारस्य साधनार्थं कश्चन नियमः कृतः। स एव नियमः पुनरुपयुज्यते सन्दर्भान्तरे, यतोहि तत्र कश्चन समानता अस्ति, काचित् समानता अस्ति इति कृत्वा पुनः पूर्वोक्तस्य नियमस्य प्रसक्ते स्थले यदि क्रियते सः अतिदेशः भवति। तत्र अग्रे उच्यमानस्य नियमस्य यदि वर्तमाने स्थले प्रयोगः क्रियते सः प्रदेशः भवति इति अग्रे वयं द्रक्ष्यामः। अतः पूर्वोक्त ग्रन्थस्य पूर्वोक्त उत्तरोक्त विचाराणां प्रसक्ते स्थले इदानीं वर्तमाने स्थले कथं तस्य प्रयोगः पुनरुपयोगः इत्येव। अतः एतेन रूपेण अतिक्रान्तावेक्षण अनागतावेक्षणयोः च अनयोः नाम अतिदेशप्रदेशयुक्त्योश्च साम्यं वर्तते। तत्र विषयविस्तारः विषयस्य अपुनरुक्तिः। अत्र नियमस्य पुनः प्रयोगः क्रियते पूर्वोक्तस्य नियमस्य प्रसक्ते स्थले, उत्तरोत्तर वक्ष्यमाणस्य नियमस्य विद्यमाने स्थले इत्येवं साम्यमपि अस्ति। तत्र भारतीयचिन्तकानां मतिसौष्ठवं तन्त्रयुक्तिकाराणां मतिसौष्ठवमपि दृश्यते। पुनः पुनः नियमानां निर्माणापेक्षया पूर्वत्र उत्तरत्र च उक्तानां नियमानां पुनरुपयोगः रीसैक्लिङ्ग् इत्युच्यते। नाम सामान्यतः देशे रीसैक्लिङ्ग् पूर्वं सृष्टानां पुनः प्रोसेसिङ्ग् कृत्वा पुनरुपयोगः कर्तुं शक्यते। एवं इंटेलेक्चुअली अपि वी कैन रीसैकल थिंग्स, रीयूज इट फॉर अ डिफरेंट पर्पस। तदर्थम अतिदेशः प्रदेशः इति एतद् युक्तिद्वयम्। अत्र वयं प्रवृत्तं प्रसक्तम् अनुसरामः। तत्र अतिदेशो नाम उक्तेन साधनम्, उक्तेन केनचित् नियमेन वर्तमानस्य कस्यचन विषयस्य साधनं तत् अतिदेशः इत्युच्यते। दत्तस्य अदानं
ऋण अदानवद् व्याख्येयम् इति तत्र तृतीयाधिकरणे षोडशाध्याये आचार्यः कौटिल्यः कथयति, तस्य युक्तिप्रयोगं प्रदर्शयति, स्वयमेव तां युक्तिं प्रयुक्तवान् तत् प्रदर्शयति। किमस्ति अस्य विषयः? दत्तस्य अदानं कश्चन धनिकः सः संकल्पितवान्, प्रतिज्ञातवान्, उद्घृष्टवान् यत् अस्मै दीनाय किञ्चित् मया दीयते इति सर्वेषां पुरतः सः उद्घुष्टवान्। किन्तु यदा कालान्तरे सः यः दीनः गत्वा तं धनिकं पृच्छति, महोदय सर्वेषां पुरतः भवता इदं दीयते इति प्रतिज्ञातं, कृपया दीयतामिति, सः निराकरोति, न ददामि इति यदि निराकरोति, अनन्तरञ्च सः दीनः यदि न्यायालये अभियोगं करोति, महाराजस्य सभां गच्छति, तर्हि अस्याः समस्यायाः परिहारः कथं करणीयः? कश्चन धनिकः ददामि इति प्रतिज्ञां कृत्वा पुनः गत्वा पृष्ठे सति प्रतिज्ञाभङ्गं करोति चेत् तस्य कथं परिहारः इति चेत् तदर्थं नूतननियमस्य निर्माणं न कर्तव्यं। तत्र कश्चन पूर्वमेव यः नियमः कृतः तस्य अत्र पुनरुपयोगः, रिसैक्लिङ्ग्, रीयूस् वयं कर्तुं शक्नुमः। कोऽयं तादृशः पूर्वत्र कथितः नियमः? कुत्र च कथितः इति चेत् ऋण अदानवद् व्याख्येयम् इति। तन्नाम वयं अधुना प्रकृतं 16 अध्याये स्मः। 11 अध्याये ऋण अदानस्य विचारः कथितः अस्ति। तर्हि तत्र कश्चित् ऋणं स्वीकरोति, तत्र अनन्तरं न प्रत्यर्पयति, तर्हि तस्य योऽयं दण्डः, योऽयं क्रमः विहितः अस्ति। समानः कश्चन क्रमः अत्र दत्तस्य अदानं यदस्ति अत्र तस्य उपयोगः अत्रापि भवितुमर्हति इति। ऋण अदानप्रक्रियायां यः विषयः उक्तः तत् समान नियमः अत्रापि दत्तस्य अदानम् इति यदस्ति तत् सन्दर्भे अपि उपयोक्तुं शक्यते इति अतिदेश युक्तेः उदाहरणं भवति। एवं प्रदेशयुक्तेः विवरणं वयं पश्यामः। वक्तव्येन साधनं प्रदेशः, तन्नाम कालान्तरे कश्चन नियमः क्रियते, भाविनि ग्रन्थभागे योऽयं नियमः क्रियते तस्य पूर्वत्रैव उपयोगः, नाम उत्तरकालीनसन्दर्भार्थं यः निर्मितः सः पूर्वत्रैव उपयोक्तुमपि शक्यः इति। नाम एतत् सर्वं, तर्हि अत्र कश्चन प्रश्नः भवितुमर्हति, नाम उत्तरत्र एवं उच्यते इति चेत् सः पूर्वमेव उक्तः स्यात् खलु? नाम उत्तरत्र कथनापेक्षया ग्रन्थः एवमेव खलु प्रवर्तते इति चेत् न, lateral movement of the text भवितुमर्हति। तन्नाम ग्रन्थकृत् एकवारं ग्रन्थं विलिख्य सः परिष्कृतवान् इति अर्थः। वक्तव्येन साधनम् इति चेत् सः ग्रन्थस्य नियमानां, ग्रन्थगत नियमान् सः लिखितवान्, अनन्तरं ज्ञातवान् कश्चन नियमः भाविनि प्रसङ्गे नूतनतया उद्भावनीयः अथवा उद्भावितः, नाम अग्रिमे प्रकरणे सः यदि नियमः उद्भाव्यते समीचीनः, तस्य पूर्वत्रापि उपयोगः कृतः इति वक्तुं शक्यते। सो आल् दिस् इण्डिकेट्स् रिविशन् आफ् द टेक्स्ट्। यस्मिन् सन्दर्भे नूतनतया नियमस्य सृष्टिः युक्ततरा इति ग्रन्थकृत् चिन्तयति, तत्र तस्य नावीन्यम् इतरत्र सः वक्तव्येन साधनम् इत्यपि कर्तुं शक्नोति। सो एतत् सर्वं ग्रन्थपूर्णस्य ग्रन्थस्य विषये, स्वेनैव निर्मितस्य ग्रन्थस्य विषये ग्रन्थकर्तुः गतिः आसीत् इति एतत् सूचयति। सामदानभेददण्डैः वा यथा आपत्सु व्याख्यास्यामः इति कौटिल्यार्थशास्त्रस्य एव उदाहरणं द्रष्टुं शक्नुमः। तन्नाम
सप्तमे अधिकरणे चतुर्दशे अध्याये इदं वाक्यम् आयाति। किमस्ति? यः कश्चित् राजा स्वस्य राज्यं वा राज्यस्य भागं वा तत्र नष्टां कृतवान्। तन्नाम स्वस्य तत्र शासनशक्तिं नाशितवन्तः, अन्ये स्वस्य भूभागं गृहीतवन्तः, राज्याच्युतः अपि जातः अस्ति कश्चन राजा। तर्हि सः राजा च्युतां शासनशक्तिम् आक्रान्तृभ्यः आक्रान्ता यः अस्ति तस्मात् पुनः कथं प्राप्नुयात् इति चेत् सामदानभेददण्डैः वा, साम्ना दानेन भेदेन दण्डेन वा सः पुनः नष्टां राजपदवीं पुनः प्राप्तुं शक्नोति। तर्हि अग्रिमः प्रश्नः भवति, साम नाम किं, दानं नाम किं, भेदो नाम कः, दण्डो नाम कः, विव्रियतां भो इति चेत् सामदानभेददण्डानां विवरणम् आपत्सु व्याख्यास्यामः। तन्नाम आपत्प्रकरणे तस्य विवरणं कुर्मः। इदानीं पुनः स्मार्यते, वयं सप्तमे अधिकरणे चतुर्दशे अध्याये स्मः, समवायिभ्यः विश्लेषः इत्यस्मिन् अध्याये। परन्तु अस्य विवरणं युक्ततरं कुत्र इति चेत् आपत्प्रकरणम्। आपत्प्रकरणं कुत्र अस्ति? नवमाधिकरणे पञ्चमाध्याये तदिदम् आपत्प्रकरणं निरूपितं। नाना आपदः केलामिटीस् आगच्छन्ति, तत्र अभियास्यत् कर्माधिकरणम् इति कश्चन भागः अधिकरणस्य नाम। तत्र नाम नवमम् अधिकरणम् अभियास्यत् अधिकरणम् इति, तदन्तः आपत्प्रकरणम् इति पञ्चमाध्यायः। तत्र पूर्वोक्त साम दान भेद दण्डानां विवरणम् अस्ति। अत्र विशेषेण तस्य विवरणं प्राप्तुं शक्यते। पूर्वस्मिन् सन्दर्भे तस्य उपयोगः, विवरणं नाम नियमः, प्रक्रिया अत्र अस्ति। इयं प्रक्रिया तत्रापि नियोजयितुं शक्या इति एवं तत्र वक्तव्येन साधनम्। अत्र समवायिभ्यः विश्लेषः इति यः अस्ति तस्य साधनं कथम्? अग्रे यः विचारः उक्तः अस्ति, सामदानभेददण्डानां प्रक्रियाविवरणात्मकः विचारः, तदुपयुज्य प्रकृते प्रकरणे तस्य परिहारः इत्येवं वक्तव्येन साधनम् इति प्रदेशः। शास्त्रेषु अतिदेशः प्रसिद्धः, परन्तु प्रदेशतन्त्रयुक्तिः अधिकतया न दृश्यते। मीमांसायां वा वेदान्ते वा अतिदिश्यते इति बहुधा शास्त्रकाराः वदन्ति, परन्तु निगूढा इयं युक्तिः प्रदेशतन्त्रयुक्तिः बहुधा न लक्ष्यते। तत् तन्त्रयुक्ति अध्ययनेन वयं ज्ञातवन्तः। अतिदेशस्य कश्चन सहोदरः अस्ति, अतिदेशनामिका युक्तिः अस्ति, तस्य सहोदरी इति वक्तव्यं, सा अस्ति प्रदेशयुक्तिः। तस्यापि उपयोगः अवश्यं शास्त्रकृता, शोधकर्ता, ग्रन्थरचयित्रा अवश्यमेव कर्तुं शक्यते। रीयूसिङ्ग्। तर्हि नियमितं नाम निर्मितं नियमं प्रबन्धस्य विविधेषु सन्दर्भेषु यथोचितं यथा उत्तमं स्यात् तथा उपयुञ्जीत शोधकर्ता। यथा अतिक्रान्तावेक्षणे अनागतावेक्षणे च कुत्र विवरणं कर्तव्यम् इति निर्णयः क्रियते, अत्र कस्य नियमस्य कुत्र पुनरुपयोगः अत्यन्तम् उचिततमः भवति इत्यादि अनुसन्धाता विचिन्त्य अत्रापि पुनः पुनरुक्तिः पुनर्नियमकरणम् इत्यादि नापेक्षितं भवति। अत्र पुनः निष्कृष्टता ग्रन्थस्य सिद्ध्यति, ग्रन्थलाघवं सिद्ध्यति। शास्त्रकाराः सर्वदापि लाघवमेव बहुमन्यन्ते, न तु गौरवं। तस्मात् कारणात् लघुतया एकया क्रियया यदि द्वित्र कार्याणि साध्यन्ते, एका क्रिया द्व्यर्थकरी बभूव अथवा बह्वर्थकरी बभूव इति यदि उच्यते, तत्र अत्यन्तं सन्तोषम् अनुभवन्ति शास्त्रकाराः। शास्त्रं सर्वदापि लाघवपरमेव। तस्मात् लाघवसाधनार्थम् इयं युक्तिः शास्त्रकृता उपयोक्तुं शक्या, शोधकृता उपयोक्तुं शक्यते। परीक्षकः अपि
अत्र समुचितप्रयोगः अस्य कृतः वा युक्तिः प्रयोक्तव्या इति कृतमस्ति वा अथवा समुचितप्रयोगः कृतः अस्ति वा येन निष्कृष्टग्रन्थनिर्माणप्रयत्नः लक्षितः भवितुमर्हति शोधकर्तुः परीक्षकेण इति इदं युक्तिद्वयम् अतिदेशः प्रदेशः इति अन्तिमयुक्तिद्वयं स्ट्रक्चरिङ्ग् आफ् द थीसिस् इति इत्येतस्मिन् विषये वयं पश्यामः तत्र प्रसङ्गः इति युक्तिः अस्ति प्रसङ्गः 11 संख्यायां तत्र प्रसङ्गयुक्तिः भवति प्रकरणान्तरेण समानः अर्थः प्रसङ्गः पश्यन्तु सामान्यभाषायां प्रसङ्गः इत्यस्य अन्यः अर्थः परन्तु तन्त्रयुक्त्यन्तर्गतप्रसङ्गशब्दस्य प्रकरणान्तरेण समानः अर्थः इत्ययम् अर्थः तस्मात् युक्तीनाम् अध्ययनवेलायाम् अस्य अपारिभाषिकाः अर्थाः अथवा सामान्य अर्थाः ये भवन्ति ते मनसि न धारणीयाः अत्र लक्षणं यदस्ति तदाधारीकृत्य प्रवृत्तिः भवेत् युक्तीनाम् अवगमनार्थं प्रसङ्गो नाम कः प्रकरणान्तरेण समानः अर्थः नाम अव्यवहितपूर्वं केचन विचाराः उक्ताः तदव्यवहितोत्तरम् अन्ये केचन विचाराः उच्यन्ते परन्तु उत्तरत्र वक्ष्यमाणेषु विचारेषु पूर्वतः केचन विषयाः ग्राह्याः सन्ति पूर्वतनपङ्क्तिषु अथवा पूर्वतनप्रकरणे पूर्वतन पैराग्राफ् मध्ये केचन अंशाः उक्ताः उत्तरत्र ते अपि अंशाः भवेयुः तत्र किञ्चिदिव नूतनं योज्यते तदा उत्तरत्र पूर्वोक्तविषयाणां पुनरुक्तिः क्रियते वा इति चेत् न क्रियते सामान्यतः वयं किं कुर्मः सामान्यभाषायाम् अपि डिट्टो इति वयं कुर्मः एतावत्पर्यन्तं विशिष्टम् अवशिष्टं सर्वं डिट्टो यथा पूर्वमेव उक्तम् इति वयं वदामः तदेव प्रसङ्गयुक्तिः इत्युच्यते अस्यापि अत्यन्तं समुचित प्रयोगं वयं पश्यामः कौटिल्य अर्थशास्त्रे अत्र पश्यामः गूढपुरुषोत्पत्तिः इति प्रकरणं स्पै इति उच्यते खलु तत्र तस्य गूढपुरुषोत्पत्तिप्रकरणं भवति तत्र किमस्ति तस्मिन्नेव प्रकरणे इदानीं कथमासीदिति चेत् वर्तमानप्रकरणं कुत्रचित् दूरे विद्यमानं प्रकरणं पूर्वं वा स्यात् कुत्रचित् उत्तरत्र दूरे विद्यमानं प्रकरणम् इत्यादि एकस्मिन्नेव प्रकरणे अव्यवहितपूर्वं काचित् पङ्क्तिः अस्ति किमस्ति इति चेत् तदिदम् उदाहरणम् अस्माभिः सम्यक् द्रष्टव्यम् किमस्ति इति चेत् कर्षकः वृत्तिक्षीणः प्रज्ञाशौचयुक्तः गृहपतिकव्यञ्जनः कृषिकर्मप्रदिष्टायां भूमौ इति समानं पूर्वेण इति तत्र किमस्ति इति चेत् द्विविधाः गूढपुरुषाः भवन्ति एकः गृहपतिकव्यञ्जनः एकः उदास्थितः प्रथमम् उदास्थितस्य गूढपुरुषस्य विवरणं कृतं तदनन्तरम् अग्रिमपङ्क्तौ नेक्स्ट पैराग्राफ् अग्रिमवाक्यसमूहे गृहपतिकव्यञ्जन गूढपुरुषस्य विषये विवरणं क्रियते अत्र उदास्थितः नाम कः इति चेत् उदास्थितः गूढपुरुषः कः भवति इति चेत् सः कश्चन सन्यासी यतिवेषधृक् यतिरिव वेषं धरति किन्तु महाराजस्य कार्यं कर्तुम् इच्छति राज्ञः कार्येषु साह्यम् आचरितुम् इच्छति तादृशः कश्चन तत्र गूढपुरुषः भवितुमर्हति नाम यतिवेषधरः गूढपुरुषः तस्य विषये विवरणं क्रियते प्रव्राज्य प्रत्यवसितः
प्रज्ञाशौचयुक्तः उदास्थितः सः वार्ताकर्मप्रदिष्टायां भूमौ प्रभूतहिरण्यान्ते वासी कर्म कारयेत् कर्मफलाच्च सर्वप्रव्राजितानां ग्रासाच्छादन आवसथान् प्रतिविदध्यात् वृत्तिकामांश्च उपजापयेत् एतेनैव वेषेण राजार्थः चरितव्यः वेतनकाले च उपस्थातव्यमिति सर्वप्रव्राजिताश्च स्वं स्वं वर्गम् उपजपेयुः इति किञ्चन विवरणमस्ति। उदास्थितः अत्र सन्यासी वेषधृक् किन्तु प्रज्ञा शौचयुक्तः नाम अत्यन्तं तीक्ष्णबुद्धिमान् तादृशः सन्यासिवेषधृक् सः उदास्थितः गूढपुरुषः सः किं किं कुर्यादिति विवरणम् एकया पङ्क्त्या तत्र उदास्थितस्य निर्वचनं कृत्वा तस्य कर्माणि उक्तानि सन्ति। कानि कर्माणि? वार्ताकर्मप्रदिष्टायां भूमौ इति नाम यत्र वार्ता व्यापारः करणीयः तादृशभूमौ सः अत्यन्तं धनिकः भूत्वा प्रभूतहिरण्यवान् नाना शिष्ययुक्तः सन् नाना कार्याणि कारयेत् जनेभ्यः हितं यद्यत् कार्यं तत्सर्वं कारयेत् अनन्तरं तत्र समाजे प्रभावमपि जनयेत् अनन्तरं नाना जनाः तस्य समीपम् आगच्छ अहं भवतः अन्तेवासी भवितुमिच्छामि इति तदा तानपि स्वकर्मणि योजयेत् परन्तु अन्तः तान् बोधयेत् यत् भवता यत् कर्तव्यं समाजहितं मम सकाशात् हिरण्यम् इत्यादि स्वीकृत्य क्रियतां किन्तु समाजे यद्यद् प्रवर्तते राज्ञः हितम् अहितं वा तत्सर्वं श्रावणीयं राजकर्म कर्तव्यम् इति अतः एतत् सर्वं विवरणम् अग्रे एवं उदास्थितस्य गूढपुरुषस्य विवरणं कृत्वा तदुत्तरमेव गृहपतिकव्यञ्जनस्य गूढपुरुषस्य विवरणं क्रियते। कश्चन गृहस्थः पूर्वं तावत् यतेः गूढपुरुषस्य विवरणमुक्तम् अग्रे कश्चन गृहस्थः कर्षकः वृत्तिक्षीणः प्रज्ञाशौचयुक्तः गृहपतिकव्यञ्जनः इति कश्चन कृषिकर्म कृत् वृत्तिक्षीणः तस्य तत्र वृत्तिः सम्यक् न आसीत् तत्र कृषिकार्यं सम्यक् न जातं परन्तु सः प्रज्ञाशौचयुक्तः अत्यन्तं बुद्धिमान् सम्यक् विवेच्य कर्माणि कर्तुम् अर्हति तर्हि तं गूढपुरुषत्वेन संस्थापयेत्। अतः सः किं कुर्यात् पूर्वत्र तावत् वार्ताकर्मप्रदिष्टायां भूमौ इत्युक्तम् नाम यत्र व्यापारादिकं करणीयं तत्र सः उदास्थितः भवेदित्युक्तम्। अत्र एकमेव परिवर्तनं वार्ताकर्मप्रदिष्टायाम् इत्यपेक्षया कृषिकर्मप्रदिष्टायां भूमौ इति यतोहि अयं गृहस्थः कृषिकर्मरतः आसीत् तत्र क्षीणताम् अनुभूय राजकर्मणि आगतः सः किं कुर्यात् सः कुत्र स्थापनीयः इति चेत् राजा तं कृषिकर्म भूमौ तं तत्र स्थापयेत् तत्र नाना जनाः तस्मै देयाः धनं देयं सः सम्यक् कृषिकर्म कुर्यात् ये जनाः तदधीने कृषिकर्म कर्तुम् इच्छन्ति तान् सर्वान् अपि सः यथा कृषिकर्मणि धनादिकं दत्वा योजयति तान् सर्वान् राजकार्ये अपि सः योजयेत् इति एतद् विवरणं यदस्ति तद् पूर्वेण समानम् कृषिकर्मप्रदिष्टायां भूमौ इति पूर्वेण समानम् इति वार्ताकर्मप्रदिष्टायां भूमौ यद्यत् उदास्थितः करोति कृषिकर्मप्रदिष्टायां भूमौ तदेव गृहपतिकव्यञ्जनः गूढपुरुषः करोति। अतः तानि सर्वाणि वाक्यानि पूर्वोक्तानि अव्यवहितपूर्वोक्तानि वाक्यानि पुनः वक्तव्यानि न भवन्ति पूर्वेण समानं डिट्टो इति उच्यते तावदेव। तर्हि गृहपतिकव्यञ्जन गूढपुरुषस्य विवरणं संक्षिप्तं भवति अन्यत् सर्वं तत्र उदास्थितविवरणात् ग्राह्यं भवति यद् अव्यवहितपूर्वं कथितमस्ति। तस्मात् एवम् अत्र महान् ग्रन्थभारः शेषं पूर्ववत् इति वयं वदामः बहुत्र शास्त्रे अपि प्रयुज्यते परन्तु
सा प्रसङ्गतन्त्रयुक्तिः इति न ज्ञायते। ओ इयं काचित् तन्त्रयुक्तिः ग्रन्थ आकारं न्यूनीकरोति, तेन च ग्रन्थस्य स्वरूपं सम्यक् परिरक्षितं भवति इति। अन्यदपि अत्र गूढपुरुषाणां समानानि कार्याणि कानि इत्येतदपि ज्ञातं भवति अनेन। कश्चन गूढपुरुषः स्पै एव अस्ति इति चिन्तयन्तु, सः समानं पूर्वेण इति यदि ग्रन्थभागं पठति तर्हि अहम् अत्यन्तं विशिष्टः इति न, अहमपि गूढपुरुषः एव, मम अन्यप्रकारकगूढपुरुषस्य च कार्यसाम्यं वर्तते, तस्मात् तदनुगुणं मया प्रवर्तितव्यम् इति तत्र तस्मिन् शास्त्रे अपि शेषं पूर्ववत् इत्यस्य योगदानं भवति। नानाविध तत्र सैकलाजिकल् इन्पुट् अपि सः अवगन्तुं शक्नोति इत्येवम् अत्यन्तं विशिष्टा इयं तन्त्रयुक्तिः। डिट्टो इति यदुच्यते तत् प्रसङ्गशब्देन उच्यते, तदपि बुद्धिमत्तापूर्वकं तस्य प्रयोगः एवं करणीयः। अन्यदपि ग्रन्थरचनवेलायां तादृशीमेव आवलिं कुर्यात् यत्र एकत्र विवरणं क्रियते चेत् तस्य अनुवृत्तिः अग्रे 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 कर्तुं शक्यते, तथा कर्तुं शक्यते। अनुवृत्तिकरणयोग्यतया ग्रन्थस्वरूपम् आरचनीयम् इत्येतदपि अत्र प्रसङ्गतन्त्रयुक्तम्। अन्यथा किं भवति, एतत्तु अन्यत्र उक्तं चेत् पुनः तत्र महान् क्लेशः भवति। नाम समाने प्रकरणे द्वित्रस्थानानि अग्रे गत्वा वदति चेत् पुनः मण्डूकप्लुतिः इत्यादि सर्वं तत्र विशिष्ट व्यायामादिकं कृत्वा तस्य सम्बन्धः कल्पनीयः भवति। अन्यथा यदि आयोजनीयं तर्हि आरम्भे एव तत्र प्रसङ्गतन्त्रयुक्त्या तत्र ग्रन्थभागः तत्र संक्षिप्ततया प्रस्तोतुं शक्यः। अगतिकगतिरस्ति चेत् पुनः मण्डूकप्लुत्यादियुक्तयः उपयोक्ताः अपि युक्तयः सन्ति। 32 तन्त्रयुक्तिषु मण्डूकप्लुतिः न पठिता अस्ति, परन्तु तमिळ् सम्प्रदाये मण्डूकप्लुतिः दृश्यते, सा युक्तिः अस्ति। किञ्च कौटिल्य तत्र पाणिनीयग्रन्थे अपि मण्डूकप्लुतिः दृश्यते। तत्सर्वं तत्तु लाघवं न भवति, तद् गौरवमेव। तस्मात् लाघवेन यदि प्रसङ्गयुक्त्या सम्पादयितुं शक्यते तर्हि अवश्यमेव शास्त्रकृत् प्रसङ्गतन्त्रयुक्तिम् उपयुञ्जीत इति। एवं अत्र एतेन पुनरुक्तिः तत्र पुनरुक्तिः पुनर्वर्णनं तत्सर्वं निवारयितुं शक्यते। अनुसन्धात्रा सूक्ष्मदृष्ट्या अपि तत्र स्वरूपनिरूपणं सः कर्तुं शक्नोति। ग्रन्थस्य प्रकरणान्तः अपि प्रकरणस्य अन्तः अपि सः कथं तत्र स्वरूपं परिरक्षितुं शक्नोति इत्यपि वयं द्रष्टुं शक्नुमः। अनपेक्षितग्रन्थगात्रं न्यूनीकर्तुं शक्नुमः। अतः एतानपि अंशान् परीक्षकः जागरूकतया पश्येत्। पुनरुक्तिः पुनर्वर्णनम् इत्यादि सर्वं विनिवार्य यावदेव अपेक्षितम् अन्यून अनतिरिक्तरूपेण ग्रन्थकृत् ग्रन्थविचारं ग्रथितवान् वा इत्यपि परीक्षकः ग्रन्थपरीक्षकः परीक्षितुं शक्नुयात्। अन्तिमा युक्तिः अस्ति इन् स्ट्रक्चर्, नाम ग्रन्थस्य स्वरूपरचनार्थं स्वरूपनिर्माणार्थं तत्र विपर्ययः इति तन्त्रयुक्तिः। वस्तुतः अस्य च प्रसङ्गतन्त्रयुक्तेः च किञ्चित् साम्यमपि अस्ति। अत्र किमस्ति, प्रतिलोमेन साधनं विपर्ययः इति। नाम पूर्वत्र यदुक्तं तस्य तथैव अग्रे अनुवर्तनं, पूर्वोक्तं तथैव दृश्यताम् इति उच्यते चेत् प्रसङ्गतन्त्रयुक्तिः। पूर्वोक्तविपरीतम् अग्रे इति कथनं विपर्ययतन्त्रयुक्तिः। तेनापि विपरीतं यद् वक्तव्यं तत्सर्वं विनिवार्यते। पूर्वत्र यदुक्तं तस्य प्रतिलोमक्रमेण चिन्तनं क्रियतां, तत् उत्तरत्र तस्य योजनं भवति इति। प्रसङ्गतन्त्रयुक्तेः वैपरीत्यं क्रियते चेत् नाम युक्ते सन्दर्भे विपर्ययतन्त्रयुक्तिः भवति। उदाहरणेन अत्यन्तं
इदं स्पष्टं भवति। ग्रन्थकर्ता ग्रन्थलेखकः स्वस्य बुद्धिमत्तामपि अत्र दर्शयितुम् अर्हति। तस्य उदाहरणं वयं कौटिल्यार्थशास्त्रादेव पश्यामः। स्वयम् आचार्यः कौटिल्यः तत् प्रदत्तवान् अस्ति। परस्य वाचि वक्त्रे दृष्ट्याञ्च प्रसादं लक्षयेत् तुष्टस्य विपरीतम् अतुष्टस्य इति उदाहरणम् आचार्येण कौटिल्येन प्रदत्तमस्ति विपर्ययतन्त्रयुक्तेः कृते। दूतप्रणिधिः इत्यस्मिन् अध्याये अयं विचारः अस्ति। कश्चन दूतः यदि अन्यं राजानं द्रष्टुं गच्छति तदानीं सः अन्यदेशस्य राज्ञः वाचं वक्त्रं दृष्टिं च पश्येत्। यदि तत्र वाक् प्रसन्ना, मुखं प्रसन्नं, दृष्टिः अपि न कठोरा, तर्हि अयम् अन्यदेशस्य राजा अस्माकं राज्येन सह मया सह च तुष्टः अस्ति, तर्हि कार्यं सिद्ध्यति इति सः अवगच्छेत्। विपरीतम् अतुष्टस्य इति उच्यते। तन्नाम परस्य वाचि वक्त्रे दृष्ट्यां कठोरतां यदि लक्षयेत् तर्हि सः राजा अतुष्टः इति पूर्णं वाक्यं न कथितं। तदपेक्षया विपरीतम् अतुष्टस्य, यत्र यत्र प्रसादः अस्ति तत्र विपरीतगुणः लक्ष्यते चेत् सः महाराजः अतुष्टः इति समग्रं महत् पदसमूहयुक्तं यद् वाक्यं तस्य रचनापेक्षया विपरीतम् अतुष्टस्य इति सरलतया तत्र विचारः मनसि अपि सम्यक् स्फुरति। अतः तादृशवाक्यरचनं विपर्ययः इत्युच्यते। अनेनापि ग्रन्थस्य आकारः न्यूनः भवति, किञ्च बुद्धौ अपि ते विचाराः सम्यक् स्फुरन्ति इति एतदुदाहरणं विपरीततन्त्रयुक्तेः कौटिल्यार्थशास्त्रात्। किञ्च इदानीं सुश्रुतसंहितायाः उदाहरणं पश्यामः। कृश अल्पप्राणभीरवः दुश्चिकित्स्याः इत्युक्ते विपरीतं गृह्यते दृढादयः सुचिकित्स्याः इति। अत्रापि एवमेव विपरीततन्त्रयुक्तिः। एतत् सुश्रुतसंहितागतव्याख्यानेष्वेव विपरीततन्त्रयुक्तेः उदाहरणत्वेन इदं वाक्यं दत्तं। कृशः कश्चन अल्पप्राणः अस्ति, नाम प्राणे तत्र अल्पता दृश्यते उच्छ्वासनिश्वासयोः। भीरुश्च यदि दृश्यते कश्चन रोगी, सः दुश्चिकित्स्यः इति वयं यदि वदामः तद् विपरीतगुण अन्वितः सुचिकित्स्यः भवति। नाम कृशः तद्विरुद्ध दृढः, अल्पप्राणः नाम तत्र महाप्राणः इति न वक्तव्यम्, अपि तु दृढप्राणः इति वक्तव्यम्। अनन्तरं भीरुः नाम धीरः, तस्य विरुद्धम्। एतादृशः अस्ति चेत् रोगी सः सुचिकित्स्यः इति पुनः विस्तरेण वक्तव्यं नास्ति। तत्र दुश्चिकित्स्यस्य लक्षणादिकमुक्त्वा तद्विपरीतं विद्यमानः सुचिकित्स्यः इति उच्यते चेत् पुनः तत्र संक्षिप्तता, निष्कृष्टता इत्यादिकं सिद्ध्यति इति उदाहरणद्वयं शास्त्रद्वयादिति। एवञ्च अस्य फलितं नाम योग्ये सन्दर्भे, नाम पुनः इदमेव उच्यते इयं युक्तिः अस्ति इति कृत्वा न प्रयोक्तव्यं। यदि योग्यः सन्दर्भः आयाति अवश्यमेव प्रयोक्तव्यं वाक्यरचनोपायः अयम् इति। पुनः अनेन प्रबन्धः सुसंहतः सुव्यवस्थितश्च भवति। अयमपि अंशः यदि प्रयुक्तः न वा इति परीक्षकः वीक्षेत, तेन ग्रन्थस्य या इयं गुणवत्ता वर्धिता तदर्थं विशिष्टान् अङ्कान् अपि दातुं शक्नोति परीक्षकः विपरीततन्त्रयुक्तेः प्रयोगं पश्यन् इति। इदानीं तावत् 12 तन्त्रयुक्तयः ग्रन्थस्य स्वरूपनिर्माणे याः सहकुर्वन्ति तासां विषये दृष्टं। सारतः पश्यामः चेत् अधिकरणं विधानम् इत्येतत् प्रबन्धस्य
विषयसीमानं दर्शयति, अनन्तरं प्रबन्धे प्रकरणक्रममपि द्योतयति। तदनन्तरं ग्रन्थस्यान्तः प्रवेशः, उद्देशनिर्देशौ, तत्र बिन्दूनां सूचीकरणं तथा क्रमशः विस्तारः, अनेन विषयविकासस्य स्पष्टता भवति ग्रन्थे। किञ्च पूर्वपक्षोत्तरपक्षौ तत्र पक्षविपक्षतर्काणां विन्यासः क्रियते, तर्कपूर्णनिरूपणम् अस्मिन् ग्रन्थे वर्तते इति तत्प्रयोजनं सिद्ध्यति। एताभ्यां युक्तिभ्याम् अतिक्रान्ता अनागतावेक्षणतन्त्रयुक्त्यौ किं कुरुतः इति चेत् पूर्वोक्तस्य उत्तरत्र वक्ष्यमाणस्य च विचारस्य सङ्केतनं, किञ्च अनेन पुनरुक्तिपरिहारः, सुसंहतत्वम्, एवमेव अतिदेशप्रदेशाभ्यां एकत्र कृतस्य नियमस्य पूर्वत्र उत्तरत्र वा यथोचितं तस्य पुनरुपयोगः, किञ्च अनेन नियमप्रयोगस्य वैदग्ध्यं प्रदर्शितं भवति शोधकर्त्रा। प्रसङ्गविपर्ययौ पूर्वोक्तस्य यथावत् स्वीकारः, पूर्वोक्तस्य विपर्ययेण स्वीकारः, लाघवं रचनाकौशलं च एवं एताभ्यां युक्तिभ्यां प्रदर्शितं भवति इति कृत्वा अत्यन्तमेव अवधेयाः विषयाः तत्र एताभिः 12 तन्त्रयुक्तिभिः तत्र कथिताः वर्तन्ते। शोधकर्तृभिः, शोधपरीक्षकैश्च सम्यक् आत्मसात् कर्तव्याः। एतावता नूतन प्रयोजनवत् विषयवस्तु निर्माणार्थम् 11 तन्त्रयुक्तयः, निष्कृष्टं परिनिष्ठितं ग्रन्थमहं कथं निर्ममे इति प्रश्नवान् यदि शोधकर्ता, तदर्थम् उत्तरं प्रयच्छन्त्यः इमाः 12 तन्त्रयुक्तयः प्रस्तुताः। एतावता 23 तन्त्रयुक्तीनां तासु अवगाहनं कृतम्। अवशिष्टाः 9 तन्त्रयुक्तयः भाषापरिष्करण सहकारिण्यः भवन्ति।